आता हात जोडावे, डोळे मिटून घ्यावे आणि मनोभावे गणपतीची प्रार्थना करावी. मुदाकरात्तमोदकं सदा विमुक्तिसारकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशदेवदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं. न तेतरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरादिनिर्जरं नतादिकावदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम् महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् तरेतरोदरं वरं मरेभमक्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्करम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्तरम् सुरारिगर्वशरवणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणम् भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम्. महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजलपतिप्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषताम् सुसाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात्. नमामि तं विनायकं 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 नमामि तं विनायकम्. पार्थिवविनायक महागणपतये नमः. संगीत प्रार्थनां समर्पयामि नमस्करोमि. पार्थिव श्री सिद्धिविनायक महागणपते प्रीयताम् तत्सद्ब्रह्मार्पणमस्तु.